प्रशस्तानि प्रकृष्टानि वराणि विविधानि च अमूल्यरत्नसारं च निर्मितं विश्वकर्मणा आसनं च विचिन्त्रं च महालक्ष्मी प्रगृह्यतां शुद्धं गन्धोदकमिदं सर्ववन्दितमीप्सितं पापेद्मवह्निरूपं च गृह्यतां कमलालये पुष्पचन्दनदूर्वादिसंयुतं जाह्नवीजलं सैङ्गगर्भस्थितं स्वर्ग्यं गृह्यतां पद्मवासिनी सुगन्धिपुष्पतैलं च सुगन्धामलकीफलं देहसौन्दर्यबीजं च गृह्यतां श्रीहरेः प्रिये कार्पासजं च कृमिजं वसनं देवी गृह्यतां रत्नस्वर्णविकारं च देहभूषाविवर्धनं शोभायै श्रीकरं रत्नं भूषणं देवी गृह्यतां सर्वसौन्दर्यबीजं च सत्यशोभाकरं वरं वृक्षनिर्यासरूपं च गन्धद्रव्यादिसंयुतं श्रीकृष्णकान्ते धूपं च प्रतिगृह्यतां सुगन्धियुक्तं सुपदं चन्दनं देवी गृह्यतां जगच्चक्षुस्वरूपं च पवित्रं तिमिरापहं प्रदीपं सुखरूपं च गृह्यतां च सुरेश्वरी नानोपहाररूपं च नानारससमन्वितम् अतिस्वादुकरं चैव नैवेद्यं प्रतिगृह्यताम् अन्नं ब्रह्मस्वरूपं च प्राणरक्षणकारणं तुष्टिदं पुष्टिदं चैव देवन्यं प्रतिगृह्यतां शाल्यनजं सुपक्वं च सत्करागव्यसंयुतं स्वादुयुक्तं महालक्ष्मी परमान्नं प्रतिगृह्यतां सत्करागव्यपक्वं च सुस्वादु सुमनोहरं मया निवेदितं भक्त्या स्वस्तिकं प्रतिगृह्यतां नानाविधानि रम्याणि पक्वान्नानि फलानि च सुरभिस्तनसंत्यक्तं सुस्वादु सुमनोहरं मर्त्यामृतं सुगव्यं च गृह्यतामच्युतप्रिये सुस्वादुरससंयुक्तमिक्षुवृक्षसमुद्भवम् अग्निपक्वमतिस्वादुगुडं च प्रतिगृह्यतां यवगोधूमसस्यानां चूर्णरेणुसमुद्भवं सुपक्वं गुडगव्याक्तं मिष्टान्नं देवी गृह्यतां सस्यचूर्णोद्भवं पक्वं स्वस्तिकादिसमन्वितं मया निवेदितं भक्त्या नैवेद्यं प्रतिगृह्यतां शीतवायुप्रदं चैव दाहे च सुखदं वरं कमले गृह्यतां चेतं व्यजनं श्वेतचामरं ताम्बूलं च वरं रम्यं कर्पूरादिसुवासितं जिह्वाचेदकरं ताम्बूलं प्रतिगृह्यतां सुवासितं सुशीतं च पिपासानाशकरणं जगज्जीवनरूपं च जीवनं देवी गृह्यतां नानाऋतुषु निर्माणं बहुशोभाश्रयं वरं सुरभूपप्रियं शुद्धं माल्यं देवीं प्रतिगृह्यतां शुद्धिदं शुद्धिरूपं च सर्वमङ्गलमङ्गलं गन्धवस्तुद्भवं रम्यं गन्धं देवीं प्रगृह्यतां पुण्यतीर्थोदकं चैव विशुद्धं शुद्धिदं सदा गृह्यतां कृष्णकान्ते त्वं रम्यमाचमनीयकं रत्नसारादिनिर्माणं पुष्पचन्दनचर्चितं वस्त्रभूषणभूषाढ्यं सुतल्पं देवी गृह्यतां यद्यद्द्रव्यपूर्वं च पृथ्वीव्यामपि दुर्लभं देवभूषार्हभोग्यं च तद्द्रव्यं देवी गृह्यतां नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णवे च नमो नमः सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्यै च हर्षदात्रै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मी इन्द्रगृहे
राज्यलक्ष्मी नृपालये गृहलक्ष्मी च गृहिणाङ्गेः च गृहदेवता सुरभिसागरे जाता दक्षिणा यज्ञकामिनी अतिर्देवमाता त्वं कमला कमलालया स्वाहा त्वं च हविर्दाने कव्यदाने स्वदा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा सुभासुभा परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च सस्वस्वरं यया विना सर्वेषां च परा माता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी श्रीलक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजं वन्दे मुकुन्दप्रियं सर्वलक्ष्मीं मोक्षलक्ष्मी वरलक्ष्मी प्रसन्नाम सर्वदा।